सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तुते। चतुश्चत्वारिंशत्तमः श्लोकः। तनोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैर्बन्धीकृतमिव नवीनार्ककिरणम्। पदच्छेदः। तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरीभारतिमिरद्विषां बृन्दैः बन्दीकृतम् इव नवीनार्ककिरणम्। अन्वयः। हे भगवति, तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः प्रबलकबरीभारतिमिरद्विषां बृन्दैः बन्दीकृतं नवीनार्ककिरणमिव सिन्दूरं वहन्ती नः क्षेमं तनोतु। अत्र भगवत्याः सीमन्तसौन्दर्यातिरेकः प्रतिपादितः। सीमन्तं स्तौति। तव सीमन्तसरणिः सिन्दूरं वहन्ती नः क्षेमं तनोतु। तव भगवत्याः सीमन्तसरणिः सीमन्तरेखा कीदृशी इव सीमन्तसरणिः वदनसौन्दर्यलहरी परिवाहस्रोतःसरणिरिव सीमन्तसरणिः। इदमेकं पदम्। वदनं मुखं तस्य सौन्दर्यस्य सुन्दरभावस्य लहरी उत्सेकः तस्य परिवाहः प्रवाहः। तत्र स्रोतःसरणिरिव स्रोतसः प्रवाहस्य सरणिरिव मार्गः इव स्थिता सीमन्तसरणिः। वदनलावण्यकल्लोलस्य परिवाहः निर्गममार्गः तस्य स्रोतसः अथवा वेगस्य सरणिः पन्थाः पद्धतिः इव स्थिता सीमन्तसरणिः। वदनस्य सौन्दर्यं तस्य लहरी तस्याः लहर्याः परिवाहः प्रसारः तस्य स्रोतः तस्य सरणिः मार्गः इव सीमन्तसरणिः। सीमन्तस्य सरणिः वीथी। धम्मिल्ल मध्यप्रदेशे फालूर्ध्वरेखारूप केशपद्धतिः भवति। सिन्दूररेखा इत्युच्यते। द्विधा कृत केशपाश मध्यरेखा पद्धतिः। सीमन्तसरणिः का इव दृश्यते? वदनसौन्दर्यलहरी परिवाहस्रोतसरणिरिव। देव्याः मुखसौन्दर्यस्य प्रवाहार्थः मार्गः इव दृश्यते। वदनसौन्दर्यम् ऊर्ध्वं निःसृतमिव आभाति। तडागे जलपूरभरणे कूलभङ्गभीत्या पार्श्वद्वये समधिकजलस्य बहिः निर्गमनार्थं मार्गः भवति। भगवत्याः मुखसौन्दर्यम् इति नदीप्रवाहः तीरम् अतिक्रम्य ऊर्ध्वं प्रसरति। तस्य प्रवाहस्य मार्गः अस्ति सीमन्तसरणिः इति। सा सरणिः सिन्दूरं वहन्ती अस्ति। सिन्दूररेखायां सिन्दूरं धार्यते ननु? सिन्दूरं किमिव दृश्यते? पश्यामः। प्रबल
कबरीभारतिमिरद्विषां बृन्दैः बन्दीकृतं नवीनार्ककिरणमिव नवीनार्ककिरणम् इव बन्दीकृतं नवीनार्ककिरणमिव कैः बन्दीकृतं प्रबलकबरीभारतिमिरद्विषां बृन्दैः बन्दीकृतं नवीनार्ककिरणमिव सिन्दूरम् प्रबलकबरीभारतिमिरद्विषां प्रबलाः कबरीभाराः केशपाशात्मना लब्धजन्मतया प्रबलाः निबिडाः बलिष्ठाः कबरीभाराः ते एव केशपाशनिचयाः एव तिमिराणि तान्येव द्विषः शत्रवः तेषां केशपाशस्य श्यामत्वं सूचयति प्रकृष्टकेशकलापरूपतमोरूपवैरिणां समूहैः दृढतरः यः कबरीभारः वेणीसमूहः सः एव तिमिरम् अन्धकारः तदेव द्विषः शत्रवः तेषां बृन्दैः समूहैः तैः बन्दीकृतं नवीनार्ककिरणम् इव बन्दीग्रहणावरुद्धम् इव इति संभावनाया बन्दीगृहे गृहीतं बलात् बद्ध्वा स्थापितं कारागृह प्रवेशितं नवीनार्ककिरणमिव नवीनः प्रातःकालीनः अर्कः सूर्यः तस्य किरणः तम् इव बालसूर्यमयूखमिव परितः विद्यमानं तमः भित्त्वा स्थितस्य उदयसूर्यस्य किरणमिव वर्तमानं सिन्दूरं सिन्दूरपरागं रक्तद्रव्यविशेषः लोहितचूर्णविशेषः सिन्दूरं वहन्ती धारयन्ती सिन्दूररेखा सिन्दूरं दधाना नः क्षेमं तनोतु नः अस्माकं भक्तानां क्षेमं लब्धपरिपालनं क्षेमः योगक्षेमात्मकं शुभं कुशलं कल्याणं तनोतु विस्तारयतु दिशतु इत्यर्थः करोतु सेवकानां भक्तानां पूर्वजन्म पुण्यपरिपाकेन लब्धां भक्तिं परिपालयतु अम्बायाः सीमन्तसरणिः सिन्दूरं धारयन्ती अस्माकम् उपासकानां क्षेमं तनोतु इति प्रार्थना तनोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।